इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। भारतीय जनता पार्टीति दलस्य वरिष्ठनेता एवं प्रधानमन्त्री नरेन्द्र मोदी अद्य अकथयत् यत् इण्डी इत्याख्यं संयुक्तदलं निकषास्पष्टदृष्टिकोणस्य विश्वसनीयतायाश्च अभावो विद्यते। भारतीयतटरक्षकपोतेन ICGS वीरा इत्यनेन बंगालखात्याम् आन्ध्रप्रदेशतटस्य समीपे नवमत्स्यजीविनः उद्धारिताः। माइक्रोसॉफ्ट संस्थया सञ्चेतिता यत् चीनदेशः कृत्रिमबुद्धिमत्तायाः माध्यमेन भारत अमेरिका दक्षिण कोरिया देशेषु निर्वाचनप्रक्रियां रोद्धुं सज्जतां करोति। भारतऋतुविज्ञानविभागेन अद्य महाराष्ट्र मध्यप्रदेश छत्तीसगढ़ पश्चिम बंगाल ओडिशा राज्यानां केषुचित् भागेषु नारंगवार्णिकी सञ्चेतना प्रख्यापिता। अपि च IPL इत्यस्यां क्रिकेट मालिकायां मुम्बय्याः वानखेड़े क्रीडाङ्गणे मुम्बई इंडियंस दिल्ली कैपिटल्स दलयोः मध्ये क्रीडा सम्प्रति प्रचलति। अथ वार्ताः विस्तरेण। भारतीय जनता पार्टीति दलस्य वरिष्ठनेता एवं प्रधानमन्त्री नरेन्द्र मोदी अद्य अकथयत् यत् इण्डी इत्याख्यं संयुक्तदलं निकषास्पष्टदृष्टिकोणस्य विश्वसनीयतायाश्च अभावो विद्यते। तस्य दलस्य पारस्परिकमतभेदः जनानां सम्मुखे अस्ति। अद्य बिहारराज्ये नवादायाः कुन्तीनगरे एकां नैर्वाचनिकजनसभां सम्बोधयन् प्रधानमन्त्री उक्तवान् यत् विपक्षीयसंयुक्तदलस्य नेतारः तस्य प्रदत्तवचनेभ्यः भीताः। असौ निगदितवान् यत् विपक्षः भ्रष्टाचारसंवर्धनं विकासबाधां च इच्छति। श्रीमोदी अग्रे प्रत्यपादयत् यत् अनेन साम्प्रतं यावत् सर्वाणि वचनानि पूरितानि। श्रीमोदिना आरोपितः यत् कांग्रेसदलं राष्ट्रियजनतादलम् अन्यानि विपक्षिदलानि देशविभाजनम् इच्छन्ति, यतोहि तानि दलानि एवं न वाञ्छन्ति यत् संवैधानिकविधिः सम्पूर्णदेशे क्रियान्विता भवेत्। असौ कांग्रेसदलस्य नैर्वाचनिकघोषणापत्रं तुष्टीकरणस्य प्रपत्रम् उद्घोषितवान्। प्रधानमन्त्री स्वीयवचनानि उररीकृत्य अवदत् यत् विगतेषु 10 वर्षेषु 70,300 अनुच्छेद ट्रिपल तलाक सदृशानि कार्याणि तस्य वचनान्तर्गतमेव विराजन्ते। तेनोक्तं राममन्दिरस्य स्वप्ननिर्माणः 50 वर्षाणाम् अनन्तरम् एव सम्पूरितः। कांग्रेसदलेन अस्यापि विरोधः कृतः। नैर्वाचनिकजनसभायाम् एतस्यां बिहारस्य मुख्यमन्त्री नीतीशकुमारः NDA संयुक्तदलस्य अनेके नेतारः उपस्थिताः आसन्। सप्ताहान्तर्गतं प्रधानमन्त्रिणः बिहारराज्ये इयं द्वितीया नैर्वाचनिकजनसभा वर्तते। इतः प्राक् गतसप्ताहस्य चतुर्थे दिनाङ्के श्रीमोदिना जमुई निर्वाचनक्षेत्रात् राज्येऽस्मिन् निर्वाचनप्रचाराभियानं समारब्धम्। अवधेयं वर्तते यत् नवादा संसदीयक्षेत्रात् भाजपेति दलेन विवेक ठाकुरः अवतारितः, यः भाजपायाः वरिष्ठनेतुः केन्द्रीयमन्त्रिणश्च डॉक्टर CP ठाकुरस्य पुत्रो वर्तते। लोकसभा निर्वाचनस्य प्रथमे चरणे 19 अप्रैल मासे भविष्यति। बिहारराज्ये औरंगाबाद जमुई जनपदाभ्यां सह नवादा संसदीय क्षेत्रेभ्यः मतदानम् अस्मिन्नेव चरणे भविष्यति। भारतीय तटरक्षकपोतेन ICGS वीरा इत्यनेन बंगालखात्याम् आन्ध्रप्रदेशतटस्य समीपे नवमत्स्यजीविनः उद्धारिताः। एतेषां मत्स्यजीविनां नौका अग्निकाण्डेन समुद्रे मग्नः अभवत्। रक्षामन्त्रालयेन उक्तं यत् घटनायाः स्थितिं ज्ञात्वा ICGS वीरा कतिपयेषु होरासु एव स्थाने सम्प्राप्य जीवितानां सहयोगं कृतम्। तस्मिन् उक्तं यत् सर्वेपि नवमत्स्यजीविनः ICG पोते स्थानान्तरिताः, यत्र तेभ्यः चिकित्सादलेन प्राथमिकचिकित्साः प्रदीयते। पश्चात् सर्वान् व्रणितान् मत्स्यजीविनः विशाखापत्तनम नगरस्य किंग्स जॉर्ज चिकित्सालये विशिष्टचिकित्सायै स्थानान्तरिताः। ICG पोतस्य द्रुतप्रतिक्रियया षड्होराणाम् अल्पकाले एव सम्पूर्णम् उद्धारकार्यं सम्पन्नम्।
भारतीय तटरक्षकः समुद्रे मत्स्यजीविभ्यः सहयोगं प्रदातुं प्रमुखः विभागेन सममेव समुद्रे अन्वेषण उद्धार कार्याणां राष्ट्रिय समन्वयक संस्थापि अस्ति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। माइक्रोसॉफ्ट संस्थया संचेतिता यत् चीनदेशः कृत्रिमबुद्धिमत्तायाः माध्यमेन भारत, अमेरिका, दक्षिण कोरिया देशेषु निर्वाचनप्रक्रियां रोद्धुं सज्जतां करोति। चीनद्वारा ताइवान देशस्य राष्ट्रपति नैर्वाचनावधौ परिणामानां प्रभावयितुं कृत्रिममेधया सञ्चालितस्य परीक्षणस्य अनन्तरम् इयं सञ्चेतना आगता। अस्मिन् वर्षे यूरोपीय संघम् अतिरिच्य विश्वस्य न्यूनातिन्यूनं 64 देशेषु निर्वाचनं भविष्यमाणमस्ति। एतेषु देशेषु आहत्य विश्वस्य 49% जनसंख्याः निवसन्ति। भारत ऋतुविज्ञान विभागेन अद्य महाराष्ट्र, मध्यप्रदेश, छत्तीसगढ़, पश्चिमबंगाल, ओडिशा राज्याणां केषुचित् भागेषु नारंगवार्णिकी सञ्चेतना प्रख्यापिता। एतेषु प्रख्यापितक्षेत्रेषु विद्युद्ध्वनिना सह वृष्ट्याः तीव्रवायोश्च अनुमानमपि निगदितम्। तत्रैव देशस्य पूर्वोत्तरीयक्षेत्रेषु अग्रिमे 6 दिनावधौ 50 किलोमीटर मितात्मकेन वेगेन वायुः प्रवक्ष्यति। झारखंड, पश्चिम बंगाल, ओडिशा, बिहार राज्येषु श्वः यावत् इयं स्थितिः यथावदेव भविष्यति। आन्ध्रप्रदेशे अद्य तमिलनाडु, पुडुचेरी, तेलंगाना राज्येषु च श्वः महाराष्ट्र, केरलयोः 12 दिनाङ्कं यावत् वृष्टेः, तीव्रवायोः च अनुमानं वर्तते। उत्तराखण्डे आगामिनं 6 दिवसं यावत् अल्पवृष्टिः, हिमपातश्च भविष्यति। निर्वाचनायोगेन कथितं यत् अस्य वर्षस्य लोकसभानिर्वाचनस्य मतदानघोषणायाः 20 दिनानाम् आभ्यन्तरे एव सुविधा इत्याख्ये अन्तर्जालपटले 73,000 आवेदनानि प्राप्तानि। अस्य पटलस्य माध्यमेन जनप्रदर्शन्याः आयोजनस्य, अस्थायी दलकार्यालयानाम् उद्घाटनस्य, प्रतिगृहं गत्वा प्रचारप्रसारस्य च अनुमतिं प्राप्तुं शक्यते। निर्वाचनायोगेन कथितं यत् प्राप्तानुरोधेषु 644,000 अधिकाः अनुरोधाः स्वीकृताः जाताः। अवधेयास्पदं वर्तते यत् इदं सुविधा पोर्टल पटलं निर्वाचनप्रबन्धने पारदर्शितां संवर्धयति। एतत् अन्तर्जालपटलं निर्वाचनायोगेन विकसितम् अस्ति यत् स्वतन्त्र, निष्पक्ष, पारदर्शी निर्वाचनस्य लोकतान्त्रिकसिद्धान्तानाम् अनुरूपं वर्तते। 211,000 अनुरोधाः अपि निषेधिताः, 10,000 च निरस्तीकृताः। शेष आवेदनानि प्रक्रियाधीनानि वर्तन्ते। बृहत्तमस्तरे तमिलनाडु राज्यात् 23,000 अनुरोधाः आगताः। पश्चिम बंगालतः 12,000, मध्यप्रदेशात् च 10,000 यावत् अनुरोधाः प्राप्ताः। वैश्विक स्वास्थ्य जागरूकतायाः संवर्धनाय च अद्य विश्व स्वास्थ्य दिवसः आचर्यते। विश्व स्वास्थ्य संगठनेन WHO इत्यनेन अस्मिन् वर्षे मम स्वास्थ्यं मम अधिकारः इति विषयः उद्घोषितः, येन विश्वस्य अर्धाधिक जनसंख्यायाः न्यूनातिन्यूनं 4.5 अर्बुद जनानाम् आवश्यक स्वास्थ्यसेवानां गभीराभावं दूरीकर्तुं शक्यते। IPL इत्यस्यां क्रिकेट मालिकायां मुम्बय्याः वानखेड़े क्रीडाङ्गणे मुम्बई इंडियंस दलस्य प्रतिस्पर्धा दिल्ली कैपिटल्स दलेन सह भविष्यति। दिल्ली कैपिटल्स दलेन पणकं विजित्य कन्दुकक्षेपणं स्वीकृतम्। अत्रान्तरे मुम्बई इंडियंस दलेन 35+300 धावनाङ्काः विनिर्मिताः। अद्यैव द्वितीया स्पर्धा लखनऊनगरे लखनऊ सुपर जायंट्स गुजरात टाइटन्सयोर्मध्ये भविष्यति। इति वार्ताः।